वामदेवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविघ्नाय नमः बलविघ्नाय नमः बलाय नमः बलप्रवधनाय नमः सर्वभोजनवनाय नमः वनान्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वविषर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवामेऽस्तु सदाशिवः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभावन् विश्वदा विद्वा अत्यतिष्ठन्ति कुलं पुरुष एवेदं सर्वं यद्घोरं यच्च भव्यो उदामृत्वस्यैशानः धन्येनाधोहरे वेदावानस्य महिमा अधोऽध्यायागश्च गौर्यः पादास्य विश्वभूतानि त्रिपादस्यामृतन्दवे त्रिपादो धौरेत्पुरुषः पादोऽस्येह भवान् पुनः तदा विश्वं व्यक्रामरो साशनादशने अभे तस्माद् विराडजा